ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। ओम नारायण नारायण। अयमेव आवसतः अस्य भाष्यार्थं पठामि। चक्षुः दक्षिणं प्रथमः चक्षुर्दक्षिणं दक्षिणं चक्षुः इत्युक्ते दक्षिणनेत्रं। दक्षिणनेत्रं प्रथम आवासः, मनो अनन्तरं द्वितीय आवासः, हृदयाकाशः इति तृतीय आवासः। दक्षिणचक्षुरित्युक्ते जाग्रदवस्था, दक्षिणचक्षुरित्युक्ते इन्द्रियाणि इत्येव अर्थः। इन्द्रियाणि इत्येव अर्थः। दक्षिण किमर्थम् इत्युच्यते इत्युक्ते उपासना संदर्भे तथा उक्तम्। अन्यत्र उपासना संदर्भे दक्षिणचक्षुषि ईश्वरो वर्तते। दक्षिणं किमित्युक्ते प्राधान्यात्। अत्र तु दक्षिणं नेत्रं वा वामनेत्रं वा इति भेदः नास्ति। तात्पर्यं तु इन्द्रिये अवस्थितः। इन्द्रियेषु अवस्थितः कः? जाग्रत् पुरुषः वैश्वानरः। मनसि अवस्थितः कः? तैजसः स्वप्नपुरुषः, स्वप्नावस्थाभिमानी स्वप्नपुरुषः मनसि अवस्थितः। तयं द्वितीयं स्थानं। स्वप्नकाले मनसि वर्तते। स्वप्नस्य सर्वस्यापि मनःकल्पितत्वात् मनसि अवस्थानं नाम स्वप्ने स्वप्नानुभवः इति। हृदयाकाशो नाम सुषुप्तिरेव। आकाशः इत्युक्ते आकाशवद् अव्यक्तः इति। नामरूपरहितः एव आकाशः। आकाशः आकाररहितः नामरूपरहितः। सो रूपरहितस्तु अव्यक्तमेव। अतएव हृदयं नाम अव्यक्तमेव। अतएव हृदयाकाशस्तु तृतीयः अव्यक्तमिति। तेन अथवा सुषुप्तिः इति। तेन जाग्रत् स्वप्न सुषुप्तयः इति तिस्रः अवस्थाः उक्ता भवन्ति। अयमावसत इति उक्तानुकीर्तनमेव। अयमावसत इति त्रिः कथनस्य प्रयोजनं तस्यैव अनुकीर्तनमेव। अनुकीर्तनं किं? त्रिः कृत्वः अयमावसतः इति त्रिः कृत्वः किमर्थमुच्यते? त्रिषु पर्यावर्तते आत्मा। तिसृषु अपि अवस्थासु तिसृषु अपि अवस्थासु किमुच्यते? परिवर्तते इति सूचनाय त्रिः कृत्वः उक्तः। अयमावसतः इति उक्तानुकीर्तनमेव। ओके, तेषु हि तदेव कारणमुच्यते। अनुकीर्तनं किमर्थं? तदेव कारणमुच्यते। तेषु हि आवसतेषु अयमात्मा। अत्र आवसतेषु तत्रैव अस्ति। तेषु हि आवसतेषु अयमात्मा पर्यायेण वर्तते। पर्यायेण कथं वर्तते? आत्मभावेन वर्तते। आत्मभावं विहाय न वर्तते। अहं जागृति भवामि। आत्मानं परित्यज्य नाम आत्मनः सकाशात् प्रच्युतः सन् अन्यत्र न गच्छति। आत्मरूपेण स्थितः एव जागृति वर्तते। अस्य अर्थः जाग्रत् आत्मनि कल्प्यते, स्वयं तु आत्मरूपेणैव तिष्ठति। जाग्रदवस्था आत्मनि कल्प्यते। अत्र द्विविधः अवस्थान्तरप्राप्तिः। आत्मतः प्रच्युतस्तन् अन्यत्र गच्छति वा, अवस्थायां गच्छति वा, अथवा अवस्थाम् आत्मनि कल्पयित्वा स्वरूपेणैव तिष्ठति। स्वरूपेणैव स्थितः सन् यथा स्वरूपेणैव स्थितः सन् जाग्रदवस्थाम् आयाति। यथा मनुष्यः आदौ धनिकः सन् यदा दरिद्रो भवति, निर्धनो भवति, धनं
धननाशकृतः धननाशनिमित्तं तथा भवति। यदा धननाशनिमित्तं दरिद्रो भवति, किं निमित्तोऽयं शब्दः? अय्यो, प्रत्येक अल्पविषयस्यापि यथावहं कर्तव्यं। कथं ज्ञायते? ते वदन्ति इदु ओ लैव् टेलिकास्ट् भवेत्, किन्तु अयं शब्दः तत्कृतः एव, तन्निमित्तः एव कथं ज्ञायते? ओ अनुमानेनैव। ओ अथवा कश्चन वदति, ते बालाः तेषु ये स्फोटनं कुर्वन्ति, स्फोटकाः, स्फोटकेषु कश्चन बालः आगत्य वदति न, किन्तु अन्यकारणमपि भवेत्, प्रादेशिककारणं वा नास्ति। अस्तु अस्तु। ओ अद्य किम् अभूत् किम् अथवा भवति अधुना? प्रवर्तते। ओहो अस्तु अस्तु। आवसतः इति आत्मभावेन, यथा धनिकः सन् स्वधननाशनिमित्तं दरिद्रो भवति, तदा स्वस्वरूपात् प्रच्युतः सन् दरिद्रो भवति। पूर्वं यथा धनिकः आसीत् पूर्ववन् न तिष्ठति, किन्तु नाटके यदा दरिद्रस्य पात्रं धारयति, दरिद्रस्य भिक्षुकस्य वा पात्रं धारयति, तदा स्वकीयम् आत्मनः स्वस्य धनिकत्वम् अविहाय धनिकत्वात् अप्रच्युतः सन् दरिद्रो भाति। तत्र दरिद्ररूपेण यदा भिक्षुकरूपेण भासते, तत् भास एव इति उच्यते। केवलं आभासमात्रं। कथम् आभासमात्रं? स्वस्य धनिकत्वं न नष्टं, स्वयं स्वकीयजीवने धनिकः एव सन् भिक्षुकरूपेण भाति काल्पनिकः, किन्तु अत्र धनस्य नाशनिमित्तं, धनस्य हाननिमित्तं, धनस्य प्रहाणनिमित्तं यदा दरिद्रो भवति, वस्तुतः एव आत्मविनाशनिमित्तं दरिद्रो भवति। आत्मभावेन न तिष्ठति। आत्मभावं किमुच्यते? विहाय इत्युक्ते तत् त्यक्त्वा, आत्मभावं त्यक्त्वा प्रच्युतः सन् दरिद्रो भवति। किन्तु नाटके यदा धारयति, आत्मभावम् अपरित्यज्यैव दरिद्रत्वेन भाति। तथा परमात्मा आत्मनः ब्रह्मत्वम् अपरित्यज्यैव अविहायैव जाग्रदादिरूपेण भाति। अत एव आत्मभावेन भाति। आत्मभावेन वर्तमानः, अत्र पश्य, आत्मभावेन वर्तमानः पर्यायेण तेषु आवसतेषु वर्तमानः, पर्यायेण वर्तमानः अनन्तरं किञ्चित् किमुच्यते? समानार्थकचिह्नं दद्यात्। कुतः? तस्यैव अर्थरूपः अग्रे वक्ष्यति। पर्यायेण आवसतेषु कथं भवति? अवस्थासु कथं भवति? अविद्यया भवति, न तु स्वयं, न तु आत्मभावेन न भवति, अविद्यया भवति। आत्मभावेन इत्युक्ते स्वयमेव तथा भाति इति, न तु अवस्थानाम आत्मनो अतिरिक्ताः सन्ति, यत्र यो अन्यत्र स्थानम्, अन्यत् स्थानं तत्र गच्छति इति। अवस्थाः अपि स्वयमेव, किन्तु अविद्यया अन्यदिव मन्यते, तावदेव। अविद्यया इत्युक्ते कल्पनया, भ्रान्त्या, अध्यासया। अध्यास इत्युक्ते वस्तुतः नास्ति इत्येव अर्थः। आत्मभावेन वर्तमानः कथं? पर्यायेण वर्तमानः। अत्र पश्य, पर्यायेण इत्युक्ते कथं?
पर्यायेण इत्युक्ते क्रमेण क्रमेण भवति किं क्रमेण जाग्रदनन्तरं स्वप्नः स्वप्नानन्तरं सुषुप्ति अथवा जाग्रदनन्तरं सुषुप्तिः सुषुप्तेरनन्तरं स्वप्नः स्वप्नात् पश्चात् जाग्रदिति क्रमेण भवति किं न पर्यायेण इति यद्यपि भाष्यकारैरुक्तं क्रमेण वस्तुतः न भवति कुतः क्रमस्तु लौकिकदृष्ट्या क्रमवत् भाति वस्तुतस्तु क्रमेण न गच्छति तिसृषु अपि अवस्थासु युगपदेव भवति युगपद इत्युक्ते कथम् आत्ममात्रेण स्वयं चैतन्यमात्रेण स्थित्वा मात्रेण इति इत्थम्भूत चैतन्यस्वरूपेण इति चैतन्यस्वरूपेण स्थित्वा अवस्थात्रयरूपेण भाति तावदेव पर्यायेण इत्युक्ते यदि वस्तुतः एव क्रमेण एकैकाम् अवस्थाम् अनुभवति तदा किं भवति तद् लौकिकदृष्टिः जाग्रद्दृष्टिरेव भवति जाग्रद्दृष्ट्या मनुष्यः तथा मन्यते एकैकाम् अवस्थाम् अनुक्रमेण गच्छामि इति मन्यते लौकिकाः तथैव मन्यन्ते खलु लौकिकाः जाग्रदादि अवस्थाः गच्छामि प्राप्नोमि गच्छामि इत्युक्ते प्राप्नोमि अवस्थाः द्वितीय एकवचनं द्वितीय बहुवचनं अवस्थाः गच्छामि प्राप्नोमि क्रमेण कुतः तिस्रः अपि अवस्थाः युगपत् अनुभवितुं न शक्यन्ते एकैकशः एव अनुभोक्तव्यं यदा तिस्रः अपि युगपदेव अनुभूयन्ते तदा किं भवति तिस्रः अपि अवस्थाः युगपदेव अनुभूयन्ते तदा किं भवति तिस्रः अपि विनश्यन्ति न तिष्ठन्ति तिस्रः अपि युगपत् चेत् आत्ममात्रेणैव अवस्थानं भवति तिसॄणां नास्तित्वमेव भाति तिसॄणां नास्तित्वपूर्वकं बाधपूर्वकमेव तिसॄणां युगपदवस्थानं नाम आत्ममात्रेण अवस्थानं तथैव भवति अत्र पर्यायेण उच्यते पर्यायेण इति लौकिकदृष्ट्या तथा भाति वस्तुतस्तु पर्यायो नास्ति तत्रापि तत् अनियतक्रमः न नियतक्रमः इदादृमेलिदु ಅಂತಲ್ಲ नो आदौ अवस्थात्रयमेव न युज्यते यदि अवस्थाः अङ्गीक्रियन्ते लौकिकदृष्ट्या क्रमेण गच्छामि इति भाति किन्तु क्रमेण चेत् सामान्येन जागरदनन्तरं सुषुप्तिं गत्वैव स्वप्नं गच्छति सुषुप्तिमूलकमेव सुषुप्तिगमनात् पूर्वं जाग्रदवस्थातः साक्षात् स्वप्नं पश्यति किं लौकिकः जाग्रदवस्थायां स्थित्वा स्वप्नं पश्यति किं पश्येयुः किन्तु स स्वप्नस्तु किमुच्यते हगलु कनसु डे ड्रीमिंग इति मनः कल्पना इति वदन्ति डे ड्रीमिंग ಏನು ಹೇಳ್ತಾರೆ ಸಂಸ್ಕೃತೆ ಏನೋ ಹೇಳ್ತಾರೆ ಪದಶಬ್ದಂ ನ ಸ್ಮರಾಮಿ मनोकामना साम्राज्यं तदेव मनोराज्यमिति तत्र यत्र मनोराज्यं तत्र जाग्रद्व्यक्तित्वं न नश्यति जाग्रद्व्यक्तित्वप्रज्ञापूर्वकमेव स्वप्नो भवति अत एव जाग्रदवस्थां विहाय स्वप्नं न गच्छति किन्तु वस्तुतः लौकिकदृष्ट्या व्यावहारिकदृष्ट्या जाग्रदवस्थातः सुषुप्तिं गत्वैव स्वप्नं पश्यति अत एव जाग्रदनन्तरं सुषुप्तिः सुषुप्तितः स्वप्नं स्वप्नात् पुनः सुषुप्तिं न गच्छति स्वप्नात् जागरितमेव आयाति अत एव जागरितात् सुषुप्ति सुषुप्तेः स्वप्नं स्वप्नात् जागरितम् आगच्छति अथवा स्वप्नात् सुषुप्तिमेव गच्छति कथं भवति लौकिकाः कथम् अनुभवन्ति स्वप्नात् स्वप्नं परित्यज्य गाढनिद्रां गच्छति किम् अथवा जागरितम् आगत्यैव गच्छति ओ स्वप्नात् साक्षादपि गन्तुं शक्यते
स्वप्नात् गाढनिद्रामपि गन्तुं शक्यते साक्षात् हा, ओ जागरिताद् विनैव हा, ओ इति भाति जागरितात् सरि तर्हि स्वप्नात् जागरणं कथं भवति सि स्वप्नात् प्रबोधः स्वप्नात् बहिरागमनं नाम जागरणमेव जागरणं विवा स्वप्नात् बहिः कथमायाति जागरणं विना स्वप्नत्यागः कथं भवति स्वप्नत्यागो नाम जागरणमेव स्वप्नत्यागो नाम स्वप्नानन्तरं साक्षात् सुषुप्तिं गच्छति जागरणं विना न कश्चन गच्छति तत्र जागरणमित्युक्ते अस्मत् जागृतावस्था इति नार्थः तत्रैव किमुच्यते शय्यायां स्थितः एव शय्यायां स्थितः एव स्वप्नात् जागरित्वैव सुषुप्तिं गच्छति एवं किल स्वप्नात् जागरित्वैव सुषुप्तिं गच्छति अत एव क्रमो अस्ति लौकिकदृष्ट्या क्रमः अस्ति जागरितात् सुषुप्तिः सुषुप्ते स्वप्नं स्वप्नात् पुनर्जागरणं जागरणादेव सुषुप्तिः जागरणादेव सुषुप्तिर्भवति स्वप्नात् साक्षात् सुषुप्तिः भवति न वा इति चिन्तनीयं किन्तु मम तु नास्ति इति भाति अहं तु स्वप्नात् जागरम् आगत्यैव पुनः सुषुप्तिं गच्छामि मम अनुभवस्तु एवमेव लौकिकानुभवः लौकिकानां पृच्छ अन्यानपि जनान् स्वप्नात् जागरणं विना साक्षात् सुषुप्तिं गच्छति किम् स्वप्नात् जागरणं विना प्रबोधं विना साक्षात् स्वप्नं पश्यन् सुषुप्तिं गच्छति तत्र तथा न भवति स्वप्नं मिथ्या कृत्वैव स्वप्नात् साक्षात् सुषुप्तिं गच्छति चेत् स्वप्नस्य मिथ्यात्वज्ञानं न भवति एवं किल स्वप्नस्य मिथ्यात्वज्ञानं न भवति अत्र पश्य लौकिकदृष्ट्या जागरितात् सुषुप्तिं गच्छति चेत् पुनः जागर्ति अत एव जाग्रदवस्थायाः मिथ्यात्वज्ञानं न भवति मिथ्यात्वज्ञानं न भवति अत एव जागरितात् सुषुप्तिं गच्छति पुनः जागरितमायाति ಅಂದರೆ जागरितावस्थायां ये पदार्थाः यथा अवस्थिताः आसन् यथा पूर्वमासीत् तथैव आत्मानम् अनुभवति अत एव तस्मिन्नेव जागर्मि इति मन्यते जागरितात् जागरितं बाधित्वा न उत्थितः तथैव यदि स्वप्नात् सुषुप्तिं गच्छति स्वप्नं स्वप्नः इति ज्ञानं न भवति यदि स्वप्नात् साक्षादेव सुषुप्तिं गच्छति तदा पुनः स्वप्नमेव आयाति स्वप्नस्य मिथ्यात्वज्ञानं न भवति किन्तु अस्माकं सर्वेषां स्वप्नानां मिथ्यात्वज्ञानपूर्वकमेव बहिरागच्छामः स्वप्नं त्यजामः स्वप्नत्यागपूर्वकमेव निद्रा भवति स्वप्नत्यागः कथं भवति तस्य मिथ्यात्वज्ञानपूर्वकं स्वप्नत्यागो वा मिथ्यात्वम् अविज्ञायैव स्वप्नत्यागो वा मिथ्यात्वम् अविज्ञाय स्वप्नं त्यजति चेत् साक्षादेव सुषुप्तिं गच्छति स्वप्नस्य मिथ्यात्वज्ञानं विना स्वप्नस्य मिथ्यात्वज्ञानं विना साक्षात् गच्छति तदा किं भवति पुनः जागर्ति स्वप्नमेव आयाति पुनः स्वप्नमेव आयाति तदा यं स्वप्नं त्यक्त्वा सुषुप्तिं गतः तमेव स्वप्नं पुनरायाति तस्य स्वप्नस्य मिथ्यात्वज्ञानं न भवति एवं किल यथा इयं जाग्रत् जागरितात् सुषुप्तिं गच्छति मिथ्यात्वज्ञानरहितमेव जागरितस्य मिथ्यात्वज्ञानरहितमेव सुषुप्तिं गच्छति अत एव पुनः यदा पुनः जागर्ति अस्मादेव गतोऽस्मि अत एव अत्रैव आयामि इति मन्यते यस्मात् जागरितात् निर्गतोऽस्मि तमेव प्राप्तोऽस्मि
अत एव इयं जाग्रत् मिथ्या नाभूत्, मिथ्या न अभवत्, मिथ्यात्वज्ञानं न। किन्तु यस्मात् जागर्मि इत्युक्ते मिथ्यात्वज्ञानपूर्वकं तत्रैव पुनः गन्तुं न शक्यते। अत एव वदामि, स्वप्नात् साक्षात् सुषुप्तिं गच्छति चेत् पुनः स्वप्नमायाति। कुतः? स्वप्नस्य मिथ्यात्वज्ञानपूर्वकं स्वप्नं न त्यक्तं, स्वप्नः न त्यक्तः, स्वप्नस्य पुल्लिङ्गत्वम्। अत एव स्वप्नस्य मिथ्यात्वज्ञानपूर्वकं स्वप्नः न त्यक्तः, तदा यदा जागर्ति स्वप्ने एव जागर्ति। किन्तु अस्माकं स्वप्नः मिथ्यात्वज्ञानपूर्वकमेव स्वप्नं विजहाति, मिथ्यात्वज्ञानपूर्वकमेव स्वप्नं जहाति। तदा स्वप्नस्य मिथ्यात्वे ज्ञाते सति पुनरपि स्वप्नगमनं न सम्भवति, स्वप्नस्य अभावात्। मिथ्यात्वज्ञानेन तस्य निषिद्धत्वात्, बाधितत्वात् पुनः तदेव न जागर्ति। यो बाधितो भवति तदेव पुनर्नायाति, अबाधितश्चेत् पुनः पुनः आयाति। अबाधितश्चेत् आयाति इत्युक्ते अबाधितः इत्युक्ते को अर्थः? वयं तत्रैव भवामः इत्यर्थः। अबाधितश्चेत्, अबाधितः इत्युक्ते वयं तत्रैव भवामः इत्यर्थः। अत एव बाधित्वा आयाति, मिथ्यात्वज्ञानपूर्वकं तद् विजहाति, तत्र पुनर्गन्तुं न शक्यते, पुनः गन्तुं न शक्यते। कुतः? तस्य अभावात्। किन्तु एतत् सर्वं लौकिकदृष्ट्या वदामि। लौकिकदृष्ट्या तु जाग्रदवस्थातः सुषुप्तिं गच्छति चेत् जाग्रदवस्थायाः मिथ्यात्वज्ञानपूर्वकं न गच्छति, मिथ्या इति विज्ञाय सुषुप्तिं न गच्छति। मिथ्या इति विज्ञाय गच्छति चेत् पुनः जागृत अवस्थां न याति। यदा नूतन अवस्थामेव निर्माय यस्याम् अवस्थां गच्छति, सा अवस्था नूतनैव भाति। एवं किल? ಇದೆಲ್ಲ ದೃಷ್ಟಿಭೇದ, ಕಲ್ಪನಾ ಮಾತ್ರ, ಏನಿಲ್ಲಪ್ಪ, ಎಲ್ಲ ಕಲ್ಪನಾ. ಅತ ಏವ ಜಾಗರಿತಾತ್ ಯದಾ ಸುಷುಪ್ತಿಂ ಗಚ್ಚತಿ ಜಾಗರಿತಸ್ಯ ಮಿಥ್ಯಾತ್ವಜ್ಞಾನಂ ವಿನಾ ಗಚ್ಚತಿ, ಅತ ಏವ ಯದಾ ಜಾಗರ್ತಿ ಜಾಗೃತಾವಸ್ಥಾತ್ ತಾಂ ಏವ ಜಾಗೃತ ಅವಸ್ಥಾಂ ಪ್ರಾಪ್ನೋತಿ। ಅತ ಏವ ಅಸ್ಮಿನ್ನೇವ ಜಾಗರಿತೆ ಅಸ್ಮಿ, ಅಸ್ಮಾತ್ ನಿರ್ಗತೋಸ್ಮಿ, ಪುನರತ್ರೈವ ಆಗತೋಸ್ಮಿ। ತರ್ಹಿ ಸುಷುಪ್ತಿಗಮನಂ ಜಾಗೃತಾವಸ್ಥಾಂತರ್ಗತಮೇವ ಭೂತ್। ಜಾಗೃತಾವಸ್ಥಾಂತರ್ಗತಮಿತ್ಯುಕ್ತೆ ಜಾಗೃತಾವಸ್ಥಾಯಾಃ ಮಿಥ್ಯಾತ್ವಜ್ಞಾನರಹಿತಂ, ಜಾಗೃತಾವಸ್ಥಾಯಾಃ ಮಿಥ್ಯಾತ್ವಜ್ಞಾನರಹಿತಮಿತ್ಯುಕ್ತೆ ಜಾಗೃತಾವಸ್ಥಾಭ್ಯಂತರೇ ಏವ ಸುಷುಪ್ತಿರಭೂತ್। ಜಾಗೃತಾವಸ್ಥಾ ಅಭ್ಯಂತರೇ ಜಾಗೃತಾವಸ್ಥಾ ದೃಷ್ಟ್ಯೈವ ಅಭೂತ್। किन्तु अन्यापि दृष्टिरस्ति। अत्र पश्य, जाग्रदवस्थायाः मिथ्यात्वज्ञानं नाभूत्, अन्ते जाग्रदवस्था मिथ्या अकृत्वैव निर्गतः इति। कथं जानाति? मिथ्या अकृत्वा एव मिथ्यात्वज्ञानेन विना सुषुप्तिं गतोस्मि इति कथं जानाति? केन कारणेन? यतो हि अहं पुनः जागरितं प्राप्तोस्मि, तमेव जागरितं प्राप्तोस्मि, तमेव प्रपञ्चं पश्यामि, स्थानेव जनान् यथा पूर्ववत् पश्यामि। इदं जगत् पूर्ववदेव अस्ति, अत एव पूर्वजगत् मिथ्या न कृता। पूर्वस्मिन् जगति यस्मिन् जगति अहमासं तदेव जगत् प्राप्तोस्मि इति मन्यते। अत एव जगतः मिथ्यात्वं नास्ति इति मन्यते। किन्तु अत्रापि दोषो अस्ति। सूक्ष्मतया विचार्यते सति स्वप्नावस्थायां स्थितः तथैव मन्यते। अहं अस्मिन्नेव अवस्थायाम् अत्र तु नूतनस्वप्ने आगतोस्मि इति न मन्यते।
అనాదికాలాత్ ప్రవృత్తేయం అవస్థ, అనాదికాలాత్ ప్రవృత్తోయం ప్రపంచः, అస్మిన్ ప్రపంచే అహం జాతः, అస్మిన్ ప్రపంచే స్థిత్వా నివసన్నహం అనేకవారం నిద్రాంగతః పునర్జాగర్మి, నిద్రాంగతః పునర్జాగరితోస్మి, నిద్రాంగతః జాగరితోస్మి అనేక పర్యాయం అత్రైవ ప్రపంచే జాతోస్మి, అస్మిన్నేవ వసామి, ఇయమేవ జాగ్రత్తవస్థ నిత్యా సత్యా ఇతి మన్యతే. తద్దృష్టిభేదాత్ ఏవమేవ ఇయం జాగ్రత్ తథైవ మన్యతే, భ్రాంత్యా మన్యతే. పూర్వతన జాగ్రదేవ తస్మిన్నేవ జాగ్రత్తవస్థాయాం అహం వసామి పునరాగతోస్మి ఇతి భ్రాంత్యా మన్యతే. జాగ్రత్తవస్థ జాగ్రదనుభవకాలే జాగ్రదేవ భాతి, జాగ్రత్తవస్థ జాగ్రదనుభవకాలే అనుభవకాలే, జాగ్రదనుభవ అల్ల అనుభవకాలే, యా కాచన అవస్థ అనుభవకాలే జాగ్రదేవ భాతి. స్వప్నో వా జాగ్రత్త వా భేదः నావగమ్యతే. అయం స్వప్నో వా జాగ్రత్త వా ఇతి భేదः అవగంతుం న శక్యతే. సర్వాపి అవస్థ అనుభవకాలే జాగ్రద్వతేవ భాతి. అత ఏవ అయం స్వప్నో వా జాగ్రత్త వా ఇతి కథం భేదः అవగమ్యతే. అయం నూతనావస్థా వా, ఇయం నూతనావస్థా వా, అథవా పూర్వానుభూతైవ పునరాగత అవస్థా వా. ఇయం నూతనావస్థా కిం పూర్వజాగ్రత్తవస్థాం బాధిత్వా నిద్రాంగతోస్మి ఏవం మన్యతే కిం పూర్వజాగ్రత్తవస్థాం బాధిత్వా నిద్రాంగతోస్మి అత ఏవ ఇయం నూతనావస్థా సృష్టా ఇతి మన్యతే కిం పూర్వజాగ్రత్తవస్థాయామేవ అస్మి. పూర్వజాగరితం బాధిత్వా గతశ్చేత్, పూర్వజాగరితం బాధిత్వా గతశ్చేత్ ఆగత అవస్థ పునరాగత అవస్థ నూతనా భవేత్. సర్వేపి జనాः నూతనా భవేయుः. అయమపి గృహం నూతన, యథా నూతన జన్మ భవతి, యథా మనుష్యస్య నూతన జన్మ భవతి, న కశ్చన పరిచితాः, మాతాపి న పరిచితా, పితాపి న పరిచితాः, సర్వేపి పదార్థాः నూతనతయా పరిచయः కర్తవ్యాः. సర్వేపి పదార్థాः అపరిచితాः एव భవంతి, పరిచేతవ్యాः భవంతి. अपरिचिताः परिचेतव्याः. तथा भवति किं न, किन्तु सर्वेषाम् अवस्थायां, सर्वस्य अवस्थायाम् अयं पूर्वकालादेव आयाति. अस्यामेव जागृतावस्थायां स्थित्वा अहं निद्रां गतोऽस्मि, निद्रातः निद्रां कुत्र गतोऽस्मि, जागृतावस्थायाम् एव निद्रितोऽस्मि, अत एव जागृतावस्थायामेव अस्मि, जागृतावस्था सत्यैव इति एवं मन्यते. अत एव सर्वा अपि जागरितावस्था तथैव मन्यते. अत एव तथा मतेः कारणात्, मति ಅಂದರೆ ಹಾಗೆ ಚಿಂತನ ಕಾರಣಾತ್, तथा मतेः कारणात् इयं पूर्वतन अवस्था इति निश्चेतुं न शक्यते. नूतन अवस्थापि तथैव भाति. नूतन अवस्था नाम नास्ति, सर्वापि जाग्रत अवस्था प्राचीना एव अनादिकालात् प्रवृत्ता इति भाति. अत एव नूतनावस्थापि तथैव भाति, प्राचीनापि तथैव भाति. नूतनप्राचीनयोर्भेदो नास्ति. इमं स्वप्नं बाधित्वा जाग्रत अवस्थाम् आगतः, निद्रां गच्छति, पुनः स्वप्नं पश्यति चेत् नूतनं स्वप्नं पश्यति अथवा पूर्वतनमेव, तत्र भेदः अस्ति. जाग्रत अवस्था दृष्ट्या पूर्वतन स्वप्नावस्था बाधिता. एतत् पर्यायं अतीतरात्रौ ततः दिनत्रयपूर्वरात्रौ अनुभूतस्वप्नः बाधितः. अतीतरात्रौ, अतीत ಅಂದರೆ ह्यस्तनरात्रौ दृष्टः स्वप्नः नूतनः, तस्य सस्वप्नः अन्यः, अयं स्वप्नः अन्यः इति स्वप्नयोः भेदं जागरितम् आगत्वैव मन्यते. जागरितम् आगत्य जागरितात् पूर्वतनं स्मृत्वा, जागरितात् पूर्वस्वप्नान् स्मरन् तथा वदति. किन्तु स्वप्नं यदा साक्षात् अनुभवति,
అయం నూతనస్వప్నम् అనుభవామి హ్యస్తనస్వప్నస్తు బాధిత ఏవ ఇతి మన్యతే కిం? హ్యస్తనస్వప్నः బాధితः, పశ్య, హ్యస్తనస్వప్నः బాధితः, అయం తు నూతనస్వప్నः, అత ఏవ స్వప్నాదహం న నిద్రాంగతः, స్వప్నాత్ నిద్రాంగతశ్చేత్ తస్మిన్నేవ స్వప్నే జాగర్మి, కింటు తస్మిన్నేవ స్వప్నే న జాగర్మి, నూతనం స్వప్నం అనుభవామి ఇది మన్యతే కిం? న. స్వప్నానుభవకాలే తామేవ అతిప్రాచీనాం అనాదికాలసిద్ధాం ఏవ స్వప్నాం అనుభవామి ఇది మన్యతే. అత ఏవ పూర్వస్వప్నः బాధితः అయం నూతనస్వప్నः ఇది న కశ్చన మన్యతే. తథా అనుభవः న కస్యచిత్ జాయతే. తర్హి తాత్పర్యం కిం తస్య? అంతతో గత్వా నిర్ణయः కः? నిర్ణయः నిర్ణయోయం భవతి, నిశ్చయः అయం జాయతే, నిశ్చింతతయా నిశ్చయः అయం కర్తుం శక్యతే. సర్వోపి స్వప్నः ప్రాచీన ఏవ, నూతనో నామ నాస్తి. నూతన స్వప్నో నామ నాస్తి. నూతనత్వం జాగ్రద్దృష్ట్యా భాతి, కింటు స్వప్నానుభవదృష్ట్యా న కశ్చన స్వప్నः నూతనः. సర్వోపి స్వప్నः అతిప్రాచీన అనాదికాలः, సర్వోపి స్వప్నः. తథైవ అయమపి. అత ఏవ నూతన జాగృతి ఇది కథం భాతి? సర్వోపి జాగ్రత్, సర్వమపి జాగరితం. జాగ్రత్ ఇది స్త్రీలింగः, జాగరితం ఇది నపుంసకలింగం, జాగరः ఇది పుంలింగः. సర్వమపి జాగరితం, నూతనమే, ప్రాచీనమేవ, అనాదికాలం. నకశ్చన నకించిత్ జాగరితం, నకించిత్ జాగరితం నూతనం భాతి. సర్వమపి పూర్వమహమత్ర అవసం, కంచిత్ కాలం నిద్రాంగతః, నిద్రాతః పునర్జాగర్మి, అస్మిన్నేవ జగతి ఆగతోస్మి, ఇయమేవ ఇదమేవ జగత్ మమ అనాదికాలాత్ వర్తతే, ఇదం తు సత్యమేవ నిత్యం సత్యం భవతి ఇది మన్యతే. స్వప్నే తథైవ మన్యతే. అత ఏవ అనేన కిం నిశ్చితం భవతి? అనుభవకాలే ప్రాచీనం అనాదికాల సిద్ధమేవ జగతితి యద్యపి భాతి, తదపి భ్రాంతిరేవ భవితుమర్హతి. తదపి భ్రాంతిరేవ భవేత్. అత ఏవ అస్మాత్ జాగరితాత్ అహం సుషుప్తిం గతః పునర్జాగర్మి ఇతి యది మన్యతే, తదపి భ్రాంతిరేవ. జగతః ప్రాచీనత్వం, అనాదికాలత్వం, నిత్యత్వం, సత్యత్వం భ్రాంతి అంతర్గతమేవ. స్వప్నే తథా భవతి. అత ఏవ ఏకస్వప్నः బాధితः యది మన్యతే, ఏవం మన్యతే, పూర్వతనస్వప్నः బాధితः, హ్యస్తనస్వప్నः నూతనः ఇతి స్వప్నయోః అనేకత్వం, స్వప్నానాం అనేకత్వం, పూర్వతనస్వప్నానాం బాధితత్వం, అస్య స్వప్నస్య తతో అతిరిక్తత్వం నూతనత్వం, ఏతత్ సర్వమపి జాగ్రద్దృష్ట్యా. జాగ్రద్దృష్టేః ప్రామాణికతా న భవతి. స్వప్నానుభవదృష్ట్యా సర్వోపి స్వప్నः ప్రాచీన ఏవ, సర్వోపి స్వప్నः నిత్యः ఏవ, సత్యः ఏవ. ఏవం కిల? తథైవ ఇదమపి జాగ్రత్ యద్యపి సత్యవత్ నిత్యవత్ భాతి, తథాపి యదాహం సుషుప్తిం గచ్చామి జాగరితం పరిత్యజ్యైవ గచ్చామి, పునః అస్మిన్నేవ జాగరే నాయామి. అస్మిన్నేవ జాగరితే ఆయామి కిం అథవా నూతన జాగరితం వా? భేదం పశ్య. తస్మిన్నేవ జాగరే ఆయామి అథవా నూతన జాగరే. తస్మిన్నేవ ఆయామి ఇతి యో మన్యతే జాగరితావస్థా అభిమానీ సహ. జాగరితావస్థా అభిమానవశాత్, జాగరితావస్థాయాః అభిమానవశాత్ అహం జాగరితవస్థా పురుషः, జాగరితవస్థాయాం ఏవ వసామి. అహం జాగరితావస్థా పురుషः, జాగరితపురుషः కంచిత్ కాలం సుషుప్తిం గత్వా అత్ర పూర్వస్థానమేవ ఆగతోస్మి ఇతి యది మన్యతే జాగ్రత్తవస్థా అభిమాని. జాగ్రత్తవస్థాయాం అనాదికాలం పూర్వసిద్ధమేవ మన్యతే. పూర్వసిద్ధమిత్యుక్తే ప్రాచీనం, పూర్వసిద్ధమేవ మన్యతే. కింటు కించిత్ విచారం కురు.
जागरितात् सुषुप्तिं गच्छति चेत् जागरितं पूर्णतया गच्छति। सर्वापि जाग्रतु नूतन एव। पश्य, सर्वापि जागरित नूतन एव। कथं नूतनम्? अनुभवकाले स्वप्नः यथा प्राचीनवत् भाति, स्वप्नः प्राचीनवत् भाति, किन्तु जाग्रद्दृष्ट्या नूतन एव। एवमेव इयं जाग्रत् यद्यपि नूतन, यद्यपि प्राचीनत्वेन भाति, किन्तु आत्मानुभवदृष्ट्या इयमपि नूतन एव। प्रत्येकापि जाग्रदवस्था नूतन एव। प्रत्येकापि जाग्रदवस्था नूतन एव। यथा स्वप्नः, यथा स्वप्नः प्रत्येकोऽपि स्वप्नः अभिनवः, न तु प्राचीनमेव अनुवर्तामहे। पूर्वस्वप्नमेव प्रविश्य तदेव नानुवर्तामहे। प्रतिपर्यायं नूतनं स्वप्नमायाति। किन्तु यद्यपि प्रतिपर्यायं नूतनः एव स्वप्नः आयाति, अनुभवकाले प्राचीनमेव मन्यते। अत एव अनुभवकाले प्राचीनत्वमत्या, मति इत्युक्ते थिङ्किङ्ग्, प्राचीनत्वमत्या तत् प्राचीनत्वं न सिद्ध्यति। पश्य, स्वप्नानुभवोऽपि अनुभवकाले प्राचीनः भाति, तेन तत् प्राचीनत्वं न सिद्ध्यति। कुतः? स्वप्नात् अतिरिक्तदृष्टिः। स्वप्नात् अतिरिक्तदृष्ट्या, स्वप्नात् अतीतदृष्ट्या दृष्टे सति प्रत्येकोऽपि स्वप्नः नूतन एव। एवं किल? तथैव जाग्रदपि जागरितात् अतीतदृष्ट्या, जागरितात् अतीतदृष्ट्या, अतीत इत्युक्ते साक्षी, जागरितात् अतीतदृष्टि साक्षिरेव। एवं जागरितात् अतीतदृष्टि साक्षिदृष्ट्या प्रतिपर्यायं नूतन जाग्रदेव, किन्तु जाग्रदभिमानवशात् तत् प्राचीनं भाति। जाग्रदभिमानवशात् तत् प्राचीना भाति। यथा स्वप्नः स्वप्ने अवस्थितस्य, स्वप्ने अवस्थितपुरुषः स्वप्नानि अभिमानं कुर्वन् मन्यते, अहो अतिप्राचीनम् अनादिकालसिद्धं प्रपञ्चम् अनुभवामि, अयं तु जाग्रदेव, इयं तु जाग्रदेव, नेयं स्वप्नः, नायं स्वप्नः, इयं तु जाग्रदेव इति मन्यते। अहम् अस्मात् यद्यपि निद्रां गतोऽस्मि, तथापि अस्याम् इमामेव अवस्थां प्राप्तोऽस्मि, इमामेव अवस्थां प्राप्तोऽस्मि इति मन्यते। तर्हि स्वप्नावस्थाकाले अनादिसिद्धं प्राचीनं मन्यते, किन्तु स्वप्नात् अतीतानुभवदृष्ट्या बाधित्वैव सुषुप्ति अनुभव बाधित्वैव साक्ष्यानुभवम् आयाति। स्वप्नं बाधित्वैव आयाति। अत एव जाग्रद्दृष्ट्या दृष्टे सति स्वप्नं मिथ्या, मिथ्या इत्युक्ते बाधित्वै आयाति। तथैव साक्ष्यानुभवदृष्ट्या इयं जाग्रदवस्था बाधिता भवति, प्रतिपर्यायं नूतना भवति। बाधितश्चेत् प्रतिपर्यायं नूतना भवति। यदि नूतना न भाति, प्राचीना एव भाति इत्युक्ते अवस्थाभ्यन्तरे भ्रान्तिसिद्धः, भ्रान्त्यां स्थितः, भ्रान्त्यां स्थित्वा, अध्यासे स्थित्वा, अविद्यायां स्थित्वा तथा मन्यते। अविद्यायां स्थित्वा तथा मन्यते। गन्तव्यम्? अस्तु, ಸ್ವಲ್ಪ ಹೇಳಿ ಮುಗಿಸ್ತೀನಿ ಏನಿದೆ. ಸೊ ಭ್ರಾಂತಿವಶಾತ್ ತಥಾ ಮನ್ಯತೆ, किन्तु जागरितात् अतीतसाक्षिदृष्ट्या प्रतिपर्यायं नूतनमेव, किन्तु अनुभवकाले अनादिवत्। अनादित्वं नूतनत्वं कालबुद्ध्या भवति। कालस्तु अवस्थाभ्यन्तरे वर्तते। अत एव अवस्थाभिमानवशात् अनादिभाति, किन्तु साक्ष्यानुभवदृष्ट्या कल्पितमेव। यदा साक्ष्यानुभवदृष्ट्या कल्पितत्वं जानाति, बाधितो भवति। तदा प्रतिपर्यायं नूतनं, नूतनमित्युक्ते कल्पितमेव अर्थः। प्रतिपर्यायं नूतनमिति एकदा बाधितश्चेत् पुनः पुनः नायाति, किन्तु नूतनम् इत्यस्य अर्थः कल्पितम् एव अर्थः।
भ्रान्तित्वज्ञानमेव प्रतिपर्यायं नूतनं भवति इति वस्तुतः न कस्यचित् अनुभवो भवति, किन्तु तद् भाषा तथा व्यवहारः। भाषा इत्युक्ते व्यवहारः। संस्कृते व्यवहारः उच्यते, तद् द वे आफ् टेल्लिङ्ग् इस् ए भाषा, मीन्स् व्यवहारः। संस्कृते व्यवहारः तथा व्यवहरति। अहं प्रतिनवं प्रतिपर्यायं नूतनं स्वप्नं पश्यामि इत्युक्ते स्वप्नानुभवं विहाय साक्ष्यनुभवदृष्ट्या वदति इत्यर्थः। प्रतिपर्यायं नूतनस्वप्नं पश्यामि इत्युक्ते को अर्थः? तत् साक्षिदृष्ट्या पश्यति, अत एव स्वप्नं नूतनं भाति। नूतनम् इत्युक्ते कल्पितम् अर्थः। प्रतिपर्यायं नूतनम् इत्युक्ते को अर्थः? कल्पितमिति ज्ञातं। कल्पितत्वेन ज्ञातं स्वप्नः बाधितः अभूत्। स्वप्नः बाधितः अभूदिति ओ नूतनः इति मन्यते। नूतनत्वज्ञानं बाधितम् इति सूचयति। दृष्टिः साक्षिदृष्टिं सूचयति। साक्षिदृष्ट्या पश्यन् बाधितं मन्यते। तथैव जाग्रदपि इमं जाग्रत्, तथैव इमं जाग्रत् साक्षिदृष्ट्या पश्यति, बाधितं पश्यति। प्रतिपर्यायं नूतनाम् एव जाग्रत् पश्यति। नूतनमेव जागरितं। प्रतिपर्यायं नूतनमेव जागरितं। प्रतिपर्यायं नूतनमित्युक्ते सत्यं कल्पनमेव। प्रतिपर्यायमित्युक्ते पुनः पुनः जागरितं कः आयाति? साक्षी आयाति। अनेन किं सिद्ध्यति? स्वयं साक्षी सन् जागरितं पुनः पश्यति, अत एव प्रतिपर्यायमिति मन्यते। जागरितं प्रतिपर्यायं नूतनजागरितम् इति कथं मन्यते? कः मन्यते? साक्षिरूपेण स्थित्वैव मन्यते। साक्षित्वेन स्थित्वा मन्यते। अदर्वैस् अन्यथा प्रतिजागरितं नूतनं न भाति, प्राचीनमेव भाति। प्रतिजागरितं प्राचीनं भाति इत्युक्ते साक्षिदृष्टिर्न गृहीता इत्यर्थः। साक्षिदृष्ट्या न पश्यति, जागरितप्रमातृदृष्ट्या पश्यति। यदा जागरितप्रमातृदृष्ट्या पश्यति तमेव जागरितं पश्यति, प्राचीनजागरितं। तमेव जागरितं प्राप्तोऽस्मि, पूर्वमनुभूतमेव प्राप्तोऽस्मि इति मन्यते। यदा साक्षिदृष्ट्या पश्यति, ओ इदं जागरितं तु कल्पितमेव, प्रतिपर्यायं पुनः अनेकवारं कल्पितम्, अत एव कल्पितमित्युक्ते अहं साक्षित्वेन स्थित्वा पश्यामि इत्यर्थः। प्रतिपर्यायं नूतनमिति व्यवहारः। प्रतिपर्यायं नूतनमित्युक्ते एतत्पर्यायं नूतनं जागरितं पश्यामि। नूतनं जागरितं पश्यामि इत्युक्ते कः मन्यते? जागरितम् अनुभवकाले नूतनमिति न मन्यते। नूतनबुद्धिः कदा भवति? साक्षिदृष्ट्या। साक्षिदृष्ट्या यदा पश्यति, जागरितं तु कल्पितं मन्यते। कल्पितत्वात् नूतनं भाति। नूतनं शब्दस्य अर्थः कल्पितं। कल्पितं शब्दस्य अर्थः द्रष्टा साक्षित्वेन स्थित्वा पश्यति। एतत्त्रयम् एकमेव। प्रतिपर्यायं नूतनम् इत्युक्ते जागरितम् अनादिसिद्धं न मन्यते, कल्पितं मन्यते। जागरितस्य कल्पितत्वज्ञानं कदा भवति? साक्षित्वेन स्थित्वा पश्य। यदा साक्षित्वेन स्थित्वा जागरितं पश्यति, तद् कल्पितं भाति, अत एव प्रतिपर्यायं नूतनं भाति। प्रतिपर्यायं नूतनं कल्पितम् इत्युक्ते त्वं जागरिते नासि, त्वं जागरितस्य अभिमानं न करोषि, तव जागरिताभिमानं नास्ति। जागरिताभिमानं विहाय, अर्थात जाग्रत प्रमातृत्वं विहाय, अस्यार्थः जाग्रत प्रमातृत्वं विहाय साक्षित्वेन स्थितोसि, अत एव जागरितं कल्पितं मन्यसे, नूतनं मन्यसे। कल्पितं नूतनम् इति मतये, कल्पितं नूतनम् इति चिन्तनाय, कल्पितत्वनूतनत्वमतये साक्षी भवेत्। साक्षिरेव कल्पितं नूतनं मन्तुं शक्नोति। स्वप्नोऽपि प्रतिपर्यायं नूतनमिति कः मन्यते? स्वप्नानुभविता न, स्वप्नाद् अतिरिक्तज्ञाता, स्वप्नाद् अतिरिक्तज्ञानी एव, स्वप्नाद् अतिरिक्तद्रष्टा एव
स्वप्नादतिरिक्तद्रष्टैव स्वप्नं नूतनं मन्यते। स्वप्ने स्थितः नूतनं न मन्यते, प्राचीनमेव मन्यते। स्वप्नात् अतिरिक्तं स्वप्नात् बहिरागतः स्वप्नं मिथ्यात्वेन ज्ञातवानेव ओहो अयं तु प्रतिपर्यायं नूतनं, नूतनमित्युक्ते कल्पितं, कल्पितमित्युक्ते त्वं स्वप्ने नासि, स्वप्नात् बहिरागतोऽसि। एवमेव जागरितं सि जनाः कथं प्रश्नं कुर्वन्ति, स्वप्नं तु प्रतिपर्यायं नूतनं भवति, जागरितं तु तदेव भवति खलु, एवं प्रश्नं कुर्वन्ति। अस्य अर्थः एवं, स्वप्नं तु स्वप्नात् बहिस्थित्वा पश्यसि, जागरितं तु जागरितात् बहिर्न गत्वा जागरिते एव स्थित्वा, जागरितप्रमातृत्वेन स्थित्वा जागरितज्ञातृत्वेन स्थित्वैव पश्यसि। अत एव जागरितं सत्यम् अनादिसिद्धं तमेव जागरितम् अनुभवामि, तदेव इत्युक्ते पूर्वतनं, तदेव पूर्वतनं जागरितम् अनुभवामि, यत् पूर्वम् अनुभूतं तदेव इदानीमपि अनुभवामि, अनादिकालात् पूर्वतनमेव अनुभवामि इति यद् मन्यते जागरितप्रमातृत्वेन पश्यति। किन्तु जागरितमपि नूतनं भवति, नूतनमित्युक्ते कल्पितं भवति। कल्पितत्व ज्ञानाय कुत्र भवेत्? जागरितात् अतिरिक्तः, जागरितप्रमातृत्वं विहाय, जागरितप्रमातृत्वं विहाय साक्षिभावेन स्थितो भवेत्। प्रमातृत्वं विहाय साक्षिभावेन यस्तिष्ठति तस्य साक्षिणि जागरितम् अभिनवमेव, साक्षिणि जागरितं प्रतिपर्यायं नूतननाटकं। सी अहं साक्षिरूपोऽस्मि, मयि साक्षिणि जागरितं प्रतिपर्यायं नूतननाटकं, प्रतिपर्यायं कल्पनमेव, प्रतिपर्यायं नूतननाटकमेव। किन्तु नाटके मन्यते ओ पूर्वपरिचिताः जनाः, किन्तु तन्नाटकमेव, नाटके मन्यते पूर्वपरिचिताः, किन्तु नाटकं तु प्रतिपर्यायं नूतनमेव। कुतः? अहं तु साक्षिणि, पश्य, अहं साक्षित्वेन पश्यामि, चैतन्यमात्रत्वेन। अहं चैतन्यं स्थित्वा जागरितं पश्यामि, जागरितं कुत्र भवति ब्रूहि? साक्षिणि, साक्षिदृष्ट्या जागरितं कुत्र भवति? नटे नाटकवत् भवति। नट इत्युक्ते मूलपुरुषः, सत्यपुरुषः। नटे नाटकं कुत्र भवति? कल्पितमेव। नटे नाटकं यथा प्रतिपर्यायं नूतनं भवति, प्रतिपर्यायं कल्पितं भवति, साक्षिणि जाग्रदवस्था प्रतिपर्यायं नूतनं कल्पितं भवति। किन्तु यदि मन्यते अहं जागरितं नूतनं कल्पितं, नूतनं वा कल्पितं वा एक एव अर्थः। नूतनं कल्पितं न मन्ये, पूर्वानुभूतमेव अनुभवामि इत्युक्ते त्वं साक्षित्वेन स्थित्वा न पश्यसि, जाग्रत प्रमातृत्वेन स्थित्वा पश्यसि, जाग्रत प्रमातृत्वेन स्थित्वा पश्यसि। जाग्रत प्रमातृत्वं न त्यक्तं, जाग्रत प्रमातृत्वं त्यक्तं चेत्, जाग्रत प्रमातृत्वं त्यक्तं चेत् किं भाति? त्यक्तं चेत् साक्षित्वेन स्थिते, तदा साक्षित्वेन स्थित्वा जागरितं पश्यति। अहं जागरितात् नागतोऽस्मि। लौकिकाः किं मन्यन्ते? यो जागरितमेव सत्यं मन्यते, जागरितज्ञाता, जागरितात् सुषुप्तिं गतोऽस्मि, पुनः प्रत्यागतोऽस्मि। जागरितं तु मूलस्थानं, जागरितात् कञ्चित् कालं सुषुप्तिं गत्वा पुनः स्वस्थानमागतोऽस्मि इति मन्यते। जागरितं तु स्वस्थानं, कञ्चित् कालं सुषुप्तिं गत्वा स्वस्थानमागतोऽस्मि इति मन्यते। किन्तु जागरितं तु स्वस्थानं न भवति, साक्षिरेव स्वस्थानं। यदा साक्षिरेव स्वस्थानम् अथवा सुषुप्तिरेव स्वस्थानं, सुषुप्ति अथवा साक्षिरेव स्वस्थानं, तादृशसाक्षिदृष्ट्या जागरितं किं भाति? जागरितं तु अहं जागरितम् आगतोऽस्मि, आगमनाय कुत्र? अहं तु साक्षिरेव अस्मि। साक्षी कुत्र गच्छति? साक्षी यत्र यत्र गच्छति साक्षिरेव भवति। अहं यत्र यत्र गच्छामि साक्षिरेव भवामि। अतएव साक्षित्वं विहाय अन्यत्र न गच्छामि, मय्येव जागरितं कल्पितम्। अहं जागरितं न गच्छामि, जागरितं नास्त्येव, अहं तु साक्षी। साक्षी सदा भवति,
साक्षी सदा भवति, यत्र यत्र गच्छति साक्षिरेव भवति, यत्र यत्र गच्छति चैतन्यमेव भवति। चैतन्यं त्यक्त्वा प्रमातृ न भवति, चैतन्यं न त्यजति, सदा चैतन्यमात्रेण तिष्ठति। यदा सदा चैतन्यमात्रेण तिष्ठति, यत्र यत्र गच्छति, गच्छति इति कल्पना, गच्छति इति कल्पित्वा अध्यारोप्य उच्यते, गमनमेव न भवति। यत्र यत्र गच्छति अध्यारोप्य, यत्र गच्छति जागरितं गच्छति अध्यारोप्यैव गच्छति। गच्छति इत्युक्ते अहं जागरितम् इति कल्पयित्वा मन्यते। कल्पयित्वा यदा मन्यते साक्षित्व चैतन्यं न नश्यति। साक्षित्व ज्ञानम् अविनश्यन् अत्यजन्, साक्षित्व ज्ञानम् अत्यजन्नेव, अत्यजन्नेव अजहन्नेव, साक्षित्व ज्ञानम् अजहन्नेव जागरितं पश्यति। साक्षित्व ज्ञानम् अजहन् जागरितं पश्यति, जागरितं नायाति, कल्पितं पश्यति। आगमनं कुत्र? साक्षिरेव अस्मि। अत एव न आगच्छामि, सुषुप्तेः आगच्छामि इति कदा मन्यते? अहं मूलतः जागरितपुरुषः, कञ्चित् कालं तत्र गत्वा मम स्वस्थानम् आगतोऽस्मि इति जागरितपुरुषः मन्यते। किन्तु जागरितपुरुषत्वं विहाय साक्षिणं जानाति, अहं वस्तुतः एव साक्षिरस्मि। साक्षि नित्यसिद्धः, आत्मा नित्यसिद्धः, चैतन्यं नित्यसिद्धं। नित्यसिद्धश्चेत् अहं न त्यजामि, त्यक्तुं न शक्नोमि। सदा चैतन्य एव अस्मि, सदा साक्षिरेव अस्मि, सदा चैतन्यभूतोऽस्मि। यदि जागरितं गच्छामि, गमनं वस्तुतः न भवति। कल्पिततया नाटके यथा पात्रं धारयति, ओ अहं जागरितपात्रं धारयामि, तत् कल्पितं। कल्पितं चेत् नूतनं भवति। प्रतिपर्यायं नूतनं, प्रतिपर्यायं नूतनं। नूतनमित्युक्ते कल्पितं, कल्पितमित्युक्ते अहं साक्षित्वं न जहामि, साक्षिमात्रेण चैतन्यमात्रेणैव अस्मि इत्यर्थः। अतएव पर्यायेण आत्म, पर्यायेण कथा अविद्यया अत्र उच्यते नोडि। अवसतेषु पर्यायेण आत्मभावेन वर्तमानः। सी अत्र पश्य, आत्मभावेन वर्तमानः पर्यायेण गच्छति, पर्यायेण अविद्यया, पर्यायेण अविद्यया पुनः पुनः जागरितं पर्यायेण गच्छति, दीर्घकालं गाढप्रसुप्तः। सी पर्यायेण इति जाग्रद्दृष्ट्या मन्यते। सी जाग्रद्दृष्ट्या अहं निद्रां गच्छामि, सुषुप्तिं गच्छामि, निद्रां गच्छामि, स्वप्नं पश्यामि, पुनः जागरितम् आगर्मि। तिसृषु अपि अवस्थासु अहं पर्यायेण परिभ्रमामि, अहं पर्यायेण परिभ्रमामि। येषु कदा मन्यते? जागरितदृष्ट्या मन्यते। इत्युक्ते जीवदृष्ट्या, प्रमातृत्वदृष्ट्या, अज्ञानिदृष्ट्या तिसृषु अवस्थासु अहं परिभ्रमामि इति। साक्षिदृष्ट्या कल्पितत्वात् न, अहं न अवस्थासु गच्छामि न प्रत्यागच्छामि। अहं तु साक्षिः सदैव साक्षिरूपेण स्थितोऽस्मि। अवस्थाः मयि आयान्ति गच्छन्ति, आयान्ति गच्छन्ति, अहं न गच्छामि। अहमित्युक्ते स्वयं, स्वयं न गच्छामि, स्वयं तु आत्मरूपेण स्थितोऽस्मि। अवस्थाः मयि कल्पिताः भवन्ति, गच्छन्ति, कल्पिताः गच्छन्ति, विलीयन्ते, विलीनन्ति, मयि आविर्भवन्ति, विलीनन्ति, आविर्भवन्ति, विलीनन्ति, मयि प्रतीयन्ते, विलीनन्ति, प्रतीयन्ते, विलीनन्ति। चैतन्यमात्रं तु अहं तिष्ठामि। अवस्थाः मयि आविर्भवन्ति, विलीनन्ति, आविर्भवन्ति, विलीनन्ति, एवम्। अतएव अहं जागरितं न गच्छामि। ज्ञानी आत्मानं साक्षिणं विज्ञाय जागृत अवस्थां न गच्छति। किसी ज्ञानी जागृत अवस्थाम् अनुभवति किम्? अनुभवति, किन्तु जागरितं न गच्छति। ज्ञानी स्वप्नम् अनुभवति, किन्तु स्वप्नं न गच्छति। सुषुप्तिम् अनुभवति किम्? अनुभवति, किन्तु सुषुप्तिं न गच्छति। तर्हि स्वप्नगमनेन विना कथम् अनुभवति? जागरितं न गच्छति चेत् कथम् अनुभवति? जागरितं स्वयं न गच्छति, जागरितं आत्मनि आयाति। जागरितम् आत्मनि कल्पिततया प्रतीयते, स्वयं तु साक्षी तिष्ठति। स्वयं तु साक्षी तिष्ठति, जागरितम् आत्मनि कल्पिततया भाति नश्यति, भाति नश्यति, स्वप्नं भाति नश्यति, सुषुप्तिर्भाति नश्यति। स्वयं अवस्थासु पर्यायेण न गच्छति। पर्यायेण कः गच्छति? जीवो गच्छति।
जागरितपुरुषः पर्यायेण गच्छामि इति मन्यते, स्वयम् अवस्थासु न गच्छति, अवस्थाः एव आत्मनि आयान्ति, अवस्थाः एव आत्मनि कल्पिततया भान्ति, अत एव जागरितम् अनुभवति। किन्तु कथम् अनुभवति? स्वयं साक्षी सन् साक्षित्वम् अविहाय जागरितम् अनुभवति। अत एव अहं जागरितं गच्छामि, जागरितम् आगतोऽस्मि इति न मन्यते, जागरितमेव मां प्राप्तं, जागरितमेव मयि आगतम्, अहं तदेव, अहं साक्षिरेव अस्मि। जागरितं मयि आगतं, स्वप्नं मयि आगतं, सुषुप्ति मयि आगता, ಸುಷುಪ್ತಿ ಮಾಮ್ ಆಗತ, ಸುಷುಪ್ತಿ ನನ್ನಲ್ಲಿ ಬಂದಿದೆ, ನನಗೆ ಬಂದಿದೆ ಹೊರತು ನಾನು ಹೋಗ್ತೀನಿ ಅಂದಿಲ್ಲ. ಜಾಗರಿತಂ ನಾನುಭವತಿ ಅನುಭವತಿ, ಕಿಂತು ಜಾಗರಿತಂ ನ ಗಚ್ಚತಿ. ಯಥಾ ನಟಃ ಪಾತ್ರಂ ನ ಗಚ್ಚತಿ, ಪಾತ್ರಮೇವ ಆತ್ಮನಿ ಕಲ್ಪಿತಂ ಭವತಿ. ಯದಿ ಪಾತ್ರಂ ಗಚ್ಚತಿ ನಟಂ ವಿಹಾಯ ಗಚ್ಚತಿ, ನಟಂ ಪರಿತ್ಯಜ್ಯ ಗಚ್ಚತಿ, ನಟಂ ನ ಪರಿತ್ಯಜತಿ. ಅತ ಏವ सह नटं सह पात्रं न गच्छति, पात्रम् एव आत्मनि। एवम् अत एव अज्ञानी अवस्थां गच्छति, जागरितं विहाय स्वप्नं गच्छति, स्वप्नं विहाय सुषुप्तिं गच्छति, सुषुप्तिं विहाय पुनरपि जागर्ति। एवम् अवस्थासु पर्यायेण गच्छति, तस्य वस्तुतः गमनं भवति। वस्तुतः गमनं पर्यायेण गच्छति इत्युक्ते वस्तुतः गमनं, पर्यायेण गच्छति इत्युक्ते वस्तुतः गमनं, वस्तुतः गमनमित्युक्ते एकैकाम् अवस्थां परित्यज्य गच्छति, एकाम् अवस्थां त्यक्त्वा अन्यत्र गच्छति। किन्तु साक्षी त्यक्त्वा न गच्छति, त्यक्त्वा न गच्छति, साक्षिरेव तिष्ठति। जागरितां न गच्छति, जागरितमेव आत्मन्यायाति, प्रतीयते विलीनाति, स्वप्नमायाति विलीनाति, यथा थाट्वत् वृत्तिवत् मनोवृत्तिवत् आयाति गच्छति। अहं न गच्छामि न प्रत्यागच्छामि, अहं न गच्छामि न प्रत्यागच्छामि, अहं तु तथैव तिष्ठामि। एवं साक्षिणां ज्ञानम्। इति भेदः अवगतः। अद्यतनपाठे स भेदः स्पष्टीकर्तव्यः इति अवोचम्। पर्यायेण इति अविद्यया, पर्यायेण इति जाग्रद्दृष्ट्या मन्यते, तत्तु वास्तविकं मन्यते, ज्ञानी वास्तविकं न मन्यते। मयि अवस्थाः कल्पिताः, अत एव अहम् अवस्थातः अवस्थां न गच्छामि, जागरितं मय्येव कल्पितम्, अहं तु साक्षिरेव अस्मि। स्वप्नं मय्येव कल्पितम्, अहं जागरितात् स्वप्नं गच्छामि, अहं जागरितात् न गच्छामि। कुतः? अहं जागरिते न भवामि। अहं जागरितात् सुषुप्तिं न गच्छामि, सुषुप्तितः स्वप्नं न गच्छामि। कुतः? अहं जागरिते न भवामि, स्वप्ने न भवामि, सुषुप्तौ अवस्थारूपसुषुप्तौ न भवामि, अहं साक्षिरेव भवामि। अत एव अहम् अवस्थातः अवस्थान्तरं न गच्छामि, अवस्थातः अवस्थान्तरं न गच्छामि, अवस्थाः एव मयि आयान्ति, मयि विलीनान्ति, मयि आयन्ति आयान्ति नश्यन्ति, आयान्ति नश्यन्ति, अहं तु तथैव तिष्ठामि। एवं ज्ञानं यस्य भवति स ज्ञानी। भेदः अवगतः। यदि अवस्थाः अनुभवामि, एकस्याः अवस्थायाः अन्याम् अवस्थाम् अवस्थान्तरं गच्छामि, अवस्थातः अवस्थान्तरं गच्छामि यदि मन्यते स जाग्रत् प्रमाता। अवस्थायां स्थित्वैव खलु अन्यत्र गच्छति। अहं जागृत अवस्थात् स्वप्नं कथं गच्छामि? जागृते न भवामि, जागरितमेव मयि भवति, अहं जागरितात् स्वप्नं कथं गच्छामि? जागरितं मयि कल्पितं, कल्पितत्वात् अहं जागरिते न भवामि, साक्षी भवामि। स्वप्नमपि अहं जागरितात् स्वप्नं न गच्छामि, साक्षितः गच्छामि, साक्षितः गमनमपि न सम्भवति। साक्षितः स्वप्नं कथं गच्छति? स्वप्नं मयि कल्पितं। सत्यभूतचैतन्य आत्मा कथम् आत्मानं परित्यज्य अवस्थां कथं गच्छति? आत्मानं परित्यज्य अवस्थां न गच्छति, अवस्था एव मयि कल्पिता भान्ति। एवं भेदः स्पष्टः अभूत् इति मन्ये। अस्तु, ओम शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम।